मनोज्ञ दिव्यकलश श्रीपाञ्चजन्यध्वज ज्ञानाब्जाङ्कुशकल्पचक्रविलसत्पादारविन्दद्वयम् लक्ष्मी दिव्यपदाम्बुजातयुगळी जाज्वल्यमानोल्लसत् लाक्षालक्षितवक्षसं सुशरणं श्रीवेङ्कटेशं भजे सद्यो जातमनोज्ञपल्लवलसत्पाण्यम्बुजाभ्यां रमा बिभ्राणौ सभयं तु यस्य चरणौ संवाहने विक्लमम् शीघ्रं किञ्च सरोर् వెంకటరమణ గోవింద గోవింద చండ మహావాద్య శ్రీమన్నారాయణ శ్రీమన్నారాయణని శ్రీపాదమే శరణు कमला सती मुख कमल कमल हित कमल प्रिया कमल विक्रमाय नमः ओम परात्पराय नमः परब्रह्मणे नमः विभवे नमः పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్విని పెండ్లి కూతురు కొంత పెడమరలి నవ్విని పెండ్లి కూతురు भाग्ये संततस्य भाग्ये अन्ततमसावृते अनन्त सूर्य किरण तेजसा प्रकाशतेन लोकालोकजलेन वलेदस्य जम्बो प्लक्षा कुशा रोच शाखा शाल्मये पुष्कराज्ञ सप्तद्वीपैः वनमण्डितस्य भारतायं पुरुषा हिरण्मयोत्तरा पुरुहरण्यक भद्राश्वयेष भाणेरावृताख्य प्रवृतस्य इन्द्रागलेर ताम्रा भवस्ते नागा गन्धर्वाचारण सिंहलारम्भाके नवगण्डये वरेरुदस्य चैत्रार्वाणोदमोद्यानैः परिरोपितस्य विनोदयामः भद्राशैवादकामानसाके दिव्यसरोवरैः विराजितस्य गंगा यमुना सरस्वती सरयो तुंगभद्रा गोदावरी कावेराख्य पुण्य नदीभिः परिरोपितस्य भूर्भुवस्व महाजनसप्तलोकस्य लोकानां परिब्रह्माण्ड षडास्व परिभाग्यावर्णिता बहिर्मुखा महादण्डस्व परिपरिस्थिते अनेककोटि भक्ति अर्कायन्तो दिव्यमाना श्रीमद्वैकुण्ठाख्य दिव्यरत्नमयमण्डले भगवता धारयिक्ष प्रकृतिपूर्वादि गजानन्दवनमण्डलस्य सहस्रदलपरिमित महाबद्धस्य पूर्वाधीनानां सम्पञ्चवन्देषु विमलादश्च विहेवरितः तत्तर्णिव వినో భాగ్యము భూచండు భూమాలే
ತಗೊಳ್ಳಿ ಎಲ್ಲರೂ ಪ್ರಸಾದ ಒಬ್ಬೊಬ್ಬರಿಗೆ ಹಾಕಿ सत्वरजस्तनो तमो गुणात्मक त्रिलोकानां ब्रह्मणश्चतुर्मुखानां